चैनल पर आप सभी का फिर से स्वागत है। आज एकादशी है, इसलिए आज हम आपको एकादशी के मंत्रों का जाप करवाने वाले हैं। प्रिय भक्तों, एकादशी के मंत्रों का फल सबसे अधिक मिलता है, इसलिए जो भी भक्त सच्चे मन से एकादशी के दिन भगवान विष्णु के इन मंत्रों का जाप करता है, भगवान विष्णु उसकी सभी मनोकामनाएं पूर्ण करते हैं, उसके ऊपर अपार धन की वर्षा करते हैं, उसके घर में सुख समृद्धि आती है। तो चलिए जानते हैं भगवान विष्णु का वो शक्तिशाली दिव्य मंत्र। उससे पहले यदि आपने मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दें, और चैनल पर नए हैं तो चैनल को जल्दी से जल्दी सब्सक्राइब कर दें। प्रिय भक्तों, याद रहे मंत्रों का जाप सच्चे मन से करें व पूर्ण करें, तभी इसका फल मिलता है। मंत्र: ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ओम ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहु सहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते।
ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं
कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्
यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते।
ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्।  यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते। ॐ ह्रीं कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् यस्य स्मरेण मात्रेण हितं नष्टं च लभ्यते।